श्री बटुक भैरव ब्रह्म कवचम। श्री गणेशाय नमः। श्री उमा महेश्वराभ्यां नमः। श्री गुरवे नमः। श्री भैरवाय नमः। श्री दिव्योवाच। भगवन् सर्ववेत्ता त्वं देवानां प्रीतिदायकं भैरवं कवचं ब्रूहि यदि चास्ति कृपामये। प्राणत्यागं करिष्यामि यदि नो कथयिष्यसि। सत्यं सत्यं पुनः सत्यं सत्यमेव न संशयः। इत्थं दिव्या वचः श्रुत्वा प्रहस्यातिशयं प्रभो। उवाच वचनं तत्र देवदेव महेश्वरः। ईश्वर उवाच। बाटुकं कवचं दिव्यं शृणु मत्प्राणवल्लभे। चण्डिकातन्त्र सर्वस्वं बटुकस्य विशेषतः। तत्र मन्त्राद्यक्षरं तु वासुदेव स्वरूपकं। शङ्खवर्णद्वयो ब्रह्मा बटुकश्चन्द्रशेखरः। आपदुद्धारणो देवो भैरवः परिकीर्तितः। प्रवक्ष्यामि समासेन चतुर्वर्ग प्रसिद्धये। प्रणवः कामदं विद्या लज्जा बीजं च सिद्धिदं। बटुकायेति विज्ञेयं महापातकनाशनम्। आपदुद्धारणायेते त्वापदुद्धारणं नृणां। कुरुद्वयं महेशाने मोहने परिकीर्तितं। बटुकाय महेशाने स्तम्भने परिकीर्तितं। लज्जाबीजं तथा विद्यान् मुक्तिदं परिकीर्तितं। द्वाविंशत्यक्षरो मन्त्रः क्रमेण जगदीश्वरे। ॐ ह्रीं बटुकाय आपदुद्धारणाय कुरु कुरु बटुकाय ह्रीं। इसका जप कवच से पहले और बाद में 11 या 21 बार करें। ॐ अस्य श्री बटुक भैरव ब्रह्म कवचस्य भैरव ऋषेः अनुष्टुप् छन्दः। श्री बटुक भैरवो देवता मम श्री बटुक भैरव प्रसाद सिद्ध्यर्थे जपे विनियोगः। अथ पाठः। ॐ पातु नित्यं शिरसे पातु ह्रीं कण्ठदेशके। बटुकाय पातु नाभौ चापदुद्धारणाय च। कुरुद्वयं लिङ्गमूले त्वाधारे बटुकाय च। सर्वदा पातु ह्रीं बीजं बाहोर्युगलमेव च। षडङ्गसहितो देवो नित्यं रक्षतु भैरवः। ॐ ह्रीं बटुकाय सततं सर्वाङ्गं मम सर्वदा। ॐ ह्रीं पादौ महाकालः पातु वीरासनो हृदि। ॐ ह्रीं कालः शिरः पातु कण्ठदेशे तु भैरवः। गणराट् पातु जिह्वायामष्टाभिः शक्तिभिः सह। ॐ ह्रीं दण्डपाणिर्गुह्यमूले भैरवी सहितस्तथा। ॐ ह्रीं विश्वनाथः सदा पातु सर्वाङ्गं मम सर्वदा। ॐ ह्रीं अन्नपूर्णा सदा पातु चांसौ रक्षतु चण्डिका। आसिताङ्गः शिरः पातु ललाटं रुरुभैरवः। ॐ ह्रीं चण्डभैरवः पातु वक्त्रं कण्ठं श्रीक्रोधभैरवः। उन्मत्तभैरवः पातु हृदयं मम सर्वदा। ॐ ह्रीं नाभिदेशे कपाली च लिंगे भीषण भैरवः। संहार भैरवः पातु मूलाधारं च सर्वदा। ॐ ह्रीं बाहुयुग्मं सदा पातु भैरवो मम केवलं। हंसबीजं पातु हृदि सोऽहं रक्षतु पादयोः। ॐ ह्रीं प्राणापानौ समानं च उदानं व्यानमेव च रक्षतु द्वारमूले तु दश दिक्षु समन्ततः। ॐ ह्रीं प्रणवं पातु सर्वाङ्गं लज्जाबीजं महाभये। इति श्री ब्रह्मकवचं भैरवस्य प्रकीर्तितं चतुर्वर्गप्रदं नित्यं स्वयं देव प्रकाशितं। य पठेच्छृणुयान्नित्यं धारयेत् कवचोत्तमं सदानन्दमयो भूत्वा लभते परमं पदं। यः इदं कवचं देवे चिन्तयेन्मन्मुखोदितं कोटिजन्मार्जितं पापं तस्य नश्यति तत्क्षणात्। जलमध्ये अग्निमध्ये वा दुर्ग्रहे शत्रुसंकटे कवचस्मरणात् देवे सर्वत्र विजयी भवेत्। भक्तियुक्तेन मनसा कवचं पूजयेद्यदे कामतुल्यस्तु नारेणां रिपूणां च यमोपमः। तस्य पादाम्बुजद्वन्द्वं राज्ञं मुकुटभूषणं तस्य भूतिं विलोक्यैव कुबेरोपे तिरस्कृतः। यस्य विज्ञानमात्रेण मन्त्रसिद्धिर्न संशयः। इदं कवचमज्ञात्वा यो जपेत् बटुकं नरः न चाप्नोते फलं तस्य परं नरकमाप्नुयात्। मनवन्तरत्रयं स्थित्वा तिर्यग्योनेषु जायते। इह लोके महारोगे दारिद्र्येणातिपीडितः। शत्रूणां वशगो भूत्वा करपात्रे भवेज्जडः। देयं पुत्राय शिष्याय शान्ताय प्रियवादिने कार्पण्यरहितायालं बटुकभक्तिरताय च। योऽपरागे प्रदाता वै तस्य स्यादति सत्वरम्। आयुर्विद्या यशो धर्मं बलं चैव न संशयः। इति ते कथितं देवे गोपनीयं स्वयोनिवत्। इसका जप कवच से पहले और बाद में 11 या 21 बार करें। ॐ ह्रीं बटुकाय आपदुद्धारणाय कुरु कुरु बटुकाय ह्रीं। इति श्री रुद्रयामलोक्तं श्री बटुक भैरव ब्रह्म कवचं संपूर्णम्।